ओम शांति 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभोमिं विश्वतः वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकम् सर्वम् यद्भूतं यच्च भव्यम् उदामतत्त्वस्येषा नः यदन्येनातिरोहति एतावानस्य महिमा अतोऽध्यायागश्च पौरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोऽर्धौ दयित्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वम् व्यक्रामत् शासनानशने अभि तस्माद्विराट जायत विराजोऽधिपूरुषः स जातोऽत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्मता वसन्तोऽस्यासीदाज्यम् ग्रीष्मैध्मशरद्धविः सप्तास्यासन्परिधयः त्रिःसप्तसमिधः कृताः देवायद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् वशुम् तञ्यज्ञम् वरेषे प्रोक्षन् पुरुषम् जातमग्रतः तेन देवायजन्ता तस्माद्यज्ञात् सर्वहुतः संहृतम् मृषदाज्यम् पशोस्तागश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः वृचः सामानि यज्ञरे छन्दागुंसजज्ञरे तस्मात् यजुस्तस्मादजायत ये केतो भयादतः गावोहजज्ञरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधोः प्रतिधा व्यकल्पयन् मुखम् किमस्य को बाहो कावोरोपादावुच्येते ब्राह्मणो चन्द्रमा मनसो जातः चक्षोः सौर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शेर्ष्णोद्यौ समवर्तत पद्भ्याम् भौमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेदम् वरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवम् विद्वान् अमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोदः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टामिदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णन्तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परेचीनाम् मदमिच्छन्ति मेधतः यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्वैवम् ब्राह्मणो विद्यात् तस्य देवासन्वशे ग्रीष्यते लक्ष्मेश्च पत्न्यो अहोरात्रे पार्श्वे अश्विनौ गात्रम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छञ्जोरावृणीमहे गातुञ्यज्ञाय गातुञ्यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ॐ शान्तिः शान्तिः शान्तिः।